नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। यमत्र रश्मि आदौ प्रमुखवार्ताः। News headlines brought to you by KMCT Group of Institutions. प्रश्नपत्राणां चोरणं ऋणद्धीकरणाय बीजकम् अवतरत केन्द्रमन्त्रिसभा। प्रधानमन्त्रिणः अध्यक्षतायां सम्पन्नमेलने बीजकाय अङ्गीकारम् अदात्। वन्दे मातर बीजकं राज्यसभायां केन्द्रसर्वकारः देशीयगीतस्य अवमाननं पातकं विधाति। बीजके परिचर्चा सोमवारे। CJP समरं देशविरुद्धं परतोष्णीनां राष्ट्रविरुद्धतां स्पष्टयति बार् कौन्सिल् ऑफ इंडिया। रक्षकाणाम् आक्रमणाय जम्मूकश्मीरात् जनान् आनयन्। पाकिस्तानात् आक्रमणाय प्रोत्साहनम् अवाप्तमिति बार् कौन्सिल् चेयर्मन् मनन् कुमार मिश्रा। परतोष्णी समराय साहचर्यं सज्जयति विदेशशक्तयः। आक्रमणाय समूहमाध्यमैः आह्वानम्। चतुश्शताधिकाः पाकिस्तानीय सामाजिक अभिलेखाः ऋणद्धिमकरोत् देहली रक्षकगणम्। वार्ताः विस्तरेण। भारताय निश्चिते विक्रयकरे न्यूनतां विधत्तः अमेरिका। 12.5% विक्रयकरं 10% प्रति न्यूनयत। जुलै 24 दिनाङ्के विक्रयकर कालावधिः समाप्ते साहचर्ये अस्ति नूतन तारिफ् ख्यापना प्रवृत्ता। पूर्वं 12% निकुति भारताय बाधकम् आसीत्। अधुना अस्य न्यूनीकरणं कृत्वा 10% इति संजातमस्ति। US ट्रेड् प्रतिनिधि जेमिसन् ग्रीर् विषयमिदम् औद्योगिकरीत्या ज्ञापितवान् अस्ति। फेब्रुवरी मासे न्यायालयस्य निर्णयानुसारम् अधिकनिकुतिः परिष्कृता आसीत्। निर्बन्धित उद्योगस्थनियन्त्रणस्य अंगतया स्थापित 40 राज्येभ्यः 12% निकुति कृतमासीत्। भारतं मिलित्वा 17 राष्ट्राणां 10% इति न्यूनीकृतम् अस्ति। 6 राष्ट्राणां नूतन निकुति व्यवस्था कल्पिता अस्ति। वार्तादलं जनम्। CJP प्रतिषेधे देशविरुद्धशक्तीनाम् अधीनता वर्तते इति बार् कौन्सिल् ऑफ इंडिया व्यक्तयति। रक्षकान् प्रति अत्याचाराय जम्मूकश्मीरात् तथा अन्यराज्येभ्यः च जनानाम् आयोजनम् अकुर्वन् इति बार् कौन्सिल् ऑफ इंडिया अध्यक्षः मनन् कुमार मिश्रा आरोपयत्। प्रमुखव्यक्तिभ्यः रक्षाकर्तृभ्यः च प्रेषिते पत्रे अस्ति परामर्शम्। पाकिस्तानात् अत्याचाराय प्रोत्साहनम् अलभन्त। छात्रान् अत्याचारसमरात् निवर्तनाय प्रेरणां कुर्यादिति मनन् कुमार मिश्रा आवश्यम् उन्नायत्। कोक्रोच जनतादलेन श्वः अपि चर्चा करिष्यति इति केन्द्रमन्त्री JP नड्डा। सम्पन्नाः चर्चाः सौहार्दपरमासीत्। किन्तु केन्द्रसर्वकारेण प्रवृत्तचर्चायाः परम् आतङ्कतां ख्यापयति कोक्रोच जनतादलम्। धर्मेन्द्र प्रधान स्थानत्यागं नाचरति चेत् आराष्ट्रम् अत्याचाराणि कुर्वन्ति इति CJP नेतारः प्रास्तौत्। देहल्यां CJP प्रतिषेधं वर्धयन् साहचर्ये कलापसज्जीकरणं कुर्वन्ति वैदेशिकशक्तयः। समरमध्ये आक्रमणाय समूहमाध्यमेषु आह्वानं प्रवृत्तम्। 400 पाकिस्तानीय सामाजिक माध्यम अभिलेखाः देहली आरक्षकविभागः ऋणद्धिम् अकरोत्। राजधान्यां देहलीस्थाने CJP प्रतिषेधं वर्धयितुं पाकिस्तानात् प्रक्रमः प्रवृत्तः अस्ति। विद्यार्थी प्रक्षोभस्य अंकतया भारते विद्वेषम् अक्रमं च स्थापयितुं परिश्रमः कृतानां 450 पाकिस्तान सोशल मीडिया स्थानानां प्रवर्तनं मन्दीकृत्य देहली आरक्षकविभागः
व्याजसन्देशः वीडियोचित्राणाम् एडिट् कृत्वा तद्द्वारा प्रचारणं कृत्वा जनानां प्रकोपनं कर्तुम् एव एतादृशसङ्घटनानां परिश्रमः। पूर्वम् ऑपरेशन् सिन्दूर अवसरे सजीवयुक्तं विदेशशृङ्खलाः एव अधुना नीट् प्रक्षोभस्य साहचर्ये अपि व्याजवार्तां निर्माति इति दहली आरक्षकविभागेन स्थिरीकृतमस्ति। छात्राणां यथायुक्तम् आविश्यात् श्रद्धां तिरस्कृत्य प्रक्षोभं क्रमसमाधानविषयमेव परिवर्तयितुम् एतादृशानां सोशियल् मीडिया विभागानां प्रवर्तनलक्ष्यं भवति। अपरिचित सोशियल् मीडिया विभागात् आगम्यमानानां सन्देशानाम् उपरि विश्वासः मास्तु इति निर्देशः अस्ति। निजस्थितिम् अज्ञात्वा विषयं सोशियल् मीडिया द्वारा न प्रसारणं कुर्यात्। भारततलस्थाने समाधान अन्तरीक्षं नाशयितुम् उद्युक्तानां प्रचारकाणाम् उपरि सैबर् सेल् विभागस्य निरीक्षणं शक्तम् अनुवर्तनं क्रियते इति दहली आरक्षकविभागेन सूचना दत्ता अस्ति। वार्तादलं जनम्। सोनं वाङ्चुकं निराकृतः परतोष्णी नेता अभिजित् दीप्के वाङ्चुकस्य नेतृत्वे प्रचलन् समरं नास्ति। आभारतं समरं व्यापयति इति अभिजित् दीप्के व्यक्तयत्। सोनं वाङ्चुकस्य समरं समापनीयमिति सम्प्रार्थनामासीत् अभिजित् दीप्के निराकृतः। संस्कृतभाषा विगणयति केरलस्य शिक्षाक्षेत्रम्। उच्चमाध्यमिकशिक्षाकेन्द्रस्य वृत्तिसंवर्धनादिनाचरणस्य अङ्गतया प्रकाशितपरिपत्रे संस्कृतं बहिष्कृतम्। भूरिशोऽपि विषयाणां वृत्तिसाध्यताः आयोजिते परिपत्रे अस्ति संस्कृतं विगणयत। शैक्षणिकरङ्गे समाननीतिविधानं करणीयमिति आवश्यमुन्नायति देशीय अध्यापकपरिषत्। सहस्रशः छात्राः सम्पठन् नैके अध्यापकः सेवनमनुष्ठीयन् भाषाविषयं विगणयति शिक्षाक्षेत्रम्। उच्चमाध्यमिकशिक्षाकेन्द्रस्य वृत्तिसञ्चारदिनाचरणस्य अङ्गतया प्रकाशिते विज्ञापने संस्कृतं विगणयत। भूरिशोऽपि विषयाणां वृत्तिवर्धना साध्यताः आयोजिताः सन्ति। द्विवारं प्रकाशितं चेदपि स्कीम् वर्क् ऑफ आवल्यां संस्कृतं नास्ति। संस्कृतं विगणयन् हेतुना रुष्टाः सन्ति अध्यापकाः। शिक्षाक्षेत्रस्य निर्णयः धर्ममौलिकवादचिन्ताः अधीनयति वेति सन्देहं समाजे वर्तते इति अध्यापकसङ्घटनाः व्यक्तयन्ति। सर्वानपि विषयान् समान आधारेण नीतियुक्तं परिगणना करणीया मेखला भवति। यं कमपि विषयं विगणयन् घटना अङ्गीकर्तुं न शक्यते इति स्पष्टयन्ति अध्यापकाः। संस्कृतविषयाय अर्हं वृत्तिसाध्यतः परिपत्रे आयोजनं कृत्वा विवेचनं समापनीयमिति नेशनल टीचर्स यूनियन उन्नायत। नो चेत् अनीतिं विरुध्य प्रक्षोभाय सिद्धतां याति देशीय अध्यापकपरिषत्। वार्तादलं जनम्। हिमालयन नदीतटेषु वर्तमानाः 50 हिमकासाराः प्रलयहेतवः भविष्यन्ति पूर्वसूचनया केन्द्रसर्वकारः। 85,400 हिमकासाराणाम् उपग्रहनिरीक्षणे 50 कासाराः गुरुतरस्थितौ वर्तन्ते इति परिदृष्टम्। पारिस्थितिकघटनायाः व्यतिक्रमं विधाति वातावरणपरिवर्तनम्। केन्द्र जलशक्ति सहमन्त्री राजभूषण चौधरी लोकसभायां पूर्वसूचनेयम् अवतरत्। वृत्तान्तस्य विशदांशाः पश्यामः। हिमालयगिरिशिखरेषु पुनरपि प्रकृतिदुरन्तसूचना प्रचलति। 50 हिमकासराणां विस्फोटनं भूत्वा बृहती जलप्लवसाध्यता वर्तते इति केन्द्रसर्वकारस्य पूर्वसूचना। केन्द्रजलशक्तिसहमन्त्री राजभूषण चौधरी लोकसभायां विषयममुम् असूचयत। उपग्रहनिरीक्षणे परिदृष्टेषु 50,400 हिमालयकासरेषु 50 कासराः गुरुतरस्थितौ सन्ति। एते विस्फोटनं भूत्वा प्रवहति चेत् कन्दरेषु जनवासमेखलासु च प्राथमिक सुविधानां पूर्णनाशनं भविष्यति। हिमाचल प्रदेश, उत्तराखण्ड, सिक्किम, अरुणाचल प्रदेश राज्याणि गुरुतरस्थितिरियम् अभिमुखीकुर्वन्ति। नेशनल डिसास्टर मैनेजमेंट अथॉरिटी प्रमुखशास्त्रसङ्घः च सम्मिल्य कृते पठने भीतिजनकस्थितिः व्यक्तम् अभवत्। हिमाचल प्रदेश, उत्तराखण्ड, सिक्किम, अरुणाचल प्रदेश राज्येषु वर्तमानाः हिमतडागाः प्रतिदिनम् उपग्रहं निरीक्षणं करोति। सेंट्रल वाटर कमीशन निरन्तरं विशदांशान् संग्रहति। अपघातसाध्यता अभिमुखीकरणाय 50,100 कोटि रूप्यकाणां पद्धति आयोजयति केन्द्रसर्वकारः। दुरन्तसाध्यता संवेदनाय तथा प्रजानां पुनरधिवासाय साङ्केतिकविद्यानां संस्थापनाय द्रुतप्रयत्नाः प्रचलन्ति। वार्तादलं जनम्। वार्ता संस्कृतमत्र सम्बध्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।